श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। अशेषचिदचिद्वस्तुशेषिणे शेषशायिने निर्मलानन्तकल्याणनिधये विष्णवे नमः। परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरति तत् परोपाध्यालीढं विवशमशुभस्यास्पदमिति श्रुतिन्यायापेतं जगति विततं मोहनमिदं तमो येनापास्तं स हि विजयते यामुनमुनिः। श्रीमद्वेदार्थसंग्रहे क्रमप्राप्तः सप्तसप्ततितमः वर्गः। परमपुरुषः दिव्यमङ्गलविग्रहः साकारः सगुणः दिव्यास्थानरूप परमपदे विराजते। तदर्थं श्रुत्या अर्थोपपादनं समुपदर्शितम्। इतिहासपुराणाभ्यामपि प्रमाणपुरस्सरं परमपुरुषस्य दिव्यास्थानवैशिष्ट्यं कीदृशम् इति प्रतिपाद्य तस्य परमपुरुषस्य दिव्य असाधारण मंगलविग्रहविशिष्टस्य अनन्तानन्तकल्याणगुणरूपवैशिष्ट्यं यत् उपपाद्यते तद्विषये ब्रह्मसूत्रसम्मतिः अपि प्रदर्श्यते। तदानीमेव व्यासबोधायन गुहदेव भारुचि ब्रह्मनंदि द्रमिडाचार्यादि पूर्वाचार्य सम्मति पुरस्सरोऽयं मतविशेषः सिद्धांत विशेषः इत्याकारकः अर्थतत्व विशेषः प्रतिपादितो भवति, संसाधितो भवति। अतः तदिदानीं दिव्य रूप वैशिष्ट्यं परमपुरुषस्य ब्रह्मसूत्रानुगुणमपि सिद्धं भवति इति दर्शयन्ति। महर्षिणा व्यासेन यद्यपि 18 पुराणादिकं वेद विभागादिकं निखिलमपि कृतं तथापि ब्रह्मसूत्रद्वारा वेदान्तोदितस्य अर्थस्य विप्रतिपत्ति अप्रतिपत्त्यादि निवारणं कृतं, समाधानं विहितं, समन्वयः समुपदर्शितः। अतः श्रुतिवाक्योद्धृत वेदान्तोदित अर्थतत्व विशदीकरणाय प्रवृत्ते ब्रह्मसूत्रेऽपि परमपुरुषस्य दिव्यमङ्गलविग्रहविशिष्टस्य दिव्यरूपवैशिष्ट्यं कथं प्रतिपादितम् इति अस्मत्कृते उद्धृत्य दर्शयन्ति अस्मिन् ग्रन्थभागे आचार्यचरणाः। तदत्र आदौ ग्रन्थभागस्य अस्य पारायणं ब्रह्मसूत्रेण दिव्यरूपस्य सिद्धिः
परस्य ब्रह्मणो रूपवत्त्वं सूत्रकारश्च वदति अन्तस्तद्धर्मोपदेशात् इति। योऽसावादित्यमण्डलां तर्वर्तितप्तकार्तस्वरगिरिवरप्रभः सहस्रांशुशतसहस्रकिरणः गम्भीराम्भसमुद्भूत सुमृष्टनाल रविकरविकसितपुण्डरीकदलामलायते क्षणः शुभ्रूललाटः सुनासः सुस्मिताधरविद्रुमः सुरुचिरकोमलगण्डः कम्बुग्रीवः समुन्नतांसविलम्बि चारुरूपदिव्यकर्णविकिसलयः पीनवृत्तायतभुजः चारुतरताम्रकरतलानुरक्त अङ्गुलीभिः अलङ्कृतः अलङ्कृतस्तनुमध्यः विशालवक्षस्थलः समविभक्तसर्वाङ्गः अनिर्देश्य दिव्यरूपसंहननः स्निग्धवर्णः प्रबुद्धपुण्डरीकचारुचरणयुगलः स्वानुरूप पीताम्बरधरः अमलकिरीटकुण्डलहारकौस्तुभकेयूरकटकनूपुरोदरबन्धनाद्यपरिमिताश्चर्य अनन्तदिव्यभूषणः शङ्खचक्रगदाशिशार्ङ्गश्रीवत्सवनमालालङ्कृतः अनवधिकातिशयसौन्दर्याहृत अशेषमनोदृष्टिवृत्तिः लावण्यामृतपूरिताशेषचराचरभूतजातो अत्यद्भुत अचिन्त्यनित्ययौवनः पुष्पहाससुकुमारः पुण्यगन्धवासितानन्तदिगन्तरालः त्रैलोक्याक्रमणप्रवृत्तगम्भीरभावः करुणानुरागमधुरलोचनावलोकिताश्रितवर्गः पुरुषवरोदरी दृश्यते। स च निखिलजगदुदयविभवलयलीलो निरस्त समस्तहेयः समस्तकल्याणगुणनिधिः श्वेतरसमस्तवस्तुविलक्षणः परमात्मा परब्रह्म नारायण इत्यवगम्यते। तद्धर्मोपदेशात् स एष सर्वेषां लोकानामीष्टे सर्वेषां कामानां स एष सर्वेभ्यः पाप्मभ्य उदितः इत्यादिदर्शनात् तस्यैते गुणाः सर्वस्य वशी सर्वस्येषानः अपहतपाप्मा विजरो विमृत्युर्विशोको जिघत्सः सत्यकामः सत्यसङ्कल्प इत्यन्तम् विश्वतः परमं नित्यं विश्वन्नारायणं हरिं पतिं विश्वस्यात्मेश्वरम् इत्यादि वाक्यप्रतिपादिताः। पुरुषवरः दरीदृश्यते सः इत्यादि वाक्यप्रतिपादिताः। सः नारायणः इत्यवगम्यते स एषः वाक्यप्रतिपादितः। आदौ प्रतिज्ञां कृत्वा उपपादयन्ति। परस्य ब्रह्मणो रूपवत्त्वं सूत्रकारश्च वदति। सूत्रकारः महर्षिः व्यासः अपि परस्य ब्रह्मणो रूपवत्त्वं वदति।
ವ್ಯಕ್ತರೂಪೇಣ ಉಪಪಾದಯತಿ ಇತ್ಯರ್ಥಃ. ಶ್ರುತೌ ಯತ್ ಅಭಿಹಿತಂ ತತ್ ಸೂತ್ರೇಣ ಅಲ್ಪಾಕ್ಷರಂ ಅಸಂದಿಗ್ಧಂ ವ್ಯಾಪಕ ಅರ್ಥತತ್ವಂ ಸಂಗೃಹ್ಯ ಉಪಪಾದ್ಯಮಾನೆ ಸೂತ್ರೇ ಸುಸ್ಪಷ್ಟಂ ಪ್ರತಿಪಾದಯತಿ. ಕಿಮಿತಿ ಅಂತಸ್ತದ್ಧರ್ಮೋಪದೇಶಾತ್. ಧರ್ಮೋಪದೇಶಾತ್ ಕಸ್ಯ ಅಂತಃ ಪರಮಪುರುಷಸ್ಯ ಅಂತಃ. ಧರ್ಮಾಣಾಂ ಉಪದೇಶಾತ್ ಸ ಚ ಧರ್ಮಃ ಪರಮಪುರುಷೇ ವರ್ತತೆ. ಧರ್ಮಃ ರೂಪಂ ಲಕ್ಷಣಂ ಸ್ವರೂಪಂ ಗುಣಃ ಆಕಾರಃ. ಸಹ ಧರ್ಮರೂಪೇಣ ವಿದ್ಯಮಾನ ರೂಪಸ್ಯ ರೂಪಃ ತತ್ರ ಉಪಪಾದಿತಃ. ಕುತ್ರ? ಶ್ರುತೌ ಉಪಪಾದಿತಃ. ಕಿಮಿತಿ ಸ ಏಷೋ ಅಂತರಾದಿತ್ಯೇ ಹಿರಣ್ಮಯಃ ಪುರುಷಃ ದೃಶ್ಯತೆ. ಹಿರಣ್ಯಶ್ಮಶ್ರುಃ ಹಿರಣ್ಯಕೇಶಾಃ ಆಪ್ರಣಖಾತ್ ಸರ್ವಯೇವ ಸುವರ್ಣಃ. ಕಮನೀಯ ವಿಗ್ರಹ ವಿಶಿಷ್ಟರೂಪೇಣ ಸ್ವರ್ಣವರ್ಣ ವಿಶಿಷ್ಟರೂಪೇಣ ಸಹ ಪರಮಪುರುಷಃ ಅನಿತರ ಸಾಧಾರಣ ರೂಪ ವಿಶಿಷ್ಟರೂಪೇಣ ಉಪಪಾದಿತಃ. ಧರ್ಮಃ ತತ್ರ ಉಪದಿಷ್ಟಃ. ಅಪಹತ ಪಾಪ್ಮ ವಿಜರೋ ವಿಮೃತ್ಯುಃ ವಿಶೋಕಃ ಇತ್ಯಾದಿನ ಸರ್ವಸ್ಯ ವಶೀ ಅಯಂ ಸರ್ವಸ್ಯ ಈಶಾನಃ. ಏಷ ಏವ ಸರ್ವೇಷಾಂ ಕಾಮಾನಾಂ ಸರ್ವೇಭ್ಯಃ ಪಾಪ್ಮಭ್ಯಃ ಉದಿತಃ. ಅತಃ ಉದಿತಿ ನಾಮ. ಉತ್ ಇತಿ ಶಬ್ದೇನ ವ್ಯವಹ್ರಿಯಮಾಣಃ ಅಯಂ. ಉದಯಃ ಏವ ತಸ್ಯ ಸ್ವರೂಪಂ. ಏವಂ ರೂಪೇಣ ಸಹ ಪರಮಪುರುಷಃ ಅತ್ರ ಉಪಪಾದಿತಃ. ತತ್ರ ಧರ್ಮಾಣಾಂ ಉಪದೇಶಾತ್ ರೂಪಾಣಾಂ ಉಪದೇಶಾತ್ ಪರಮಪುರುಷೇ ರೂಪಂ ವರ್ತತೆ. ಪರಮಪುರುಷಃ ನಿರೂಪಃ ನ ನಿರಾಕಾರಃ ನ ನಿರ್ಗುಣಃ ನ. ಅನವಧಿಕಾತಿಶಯ ಅಸಂಖ್ಯೇಯ ಕಲ್ಯಾಣ ಗುಣಾಃ ಶ್ರುತೌ ಉಪದಿಷ್ಟಾಃ. ಅತಃ ತಸ್ಮಿನ್ ಪರಮಪುರುಷೇ ರೂಪಂ ಧರ್ಮಃ ಗುಣಃ ವರ್ತತೆ. ಏಕಸ್ಮಿನ್ ಸೂತ್ರೇ ಏವ ಇದಂ ಮಹರ್ಷಿಣಾ ವ್ಯಾಸೇನ ಭಣಿತಂ ಅಂತಸ್ತದ್ಧರ್ಮೋಪದೇಶಾತ್. ಅಸ್ಯ ಅಂತಃ ಸೂರ್ಯಮಂಡಲಾಂತರ್ವರ್ತಿ ಯೋಯಂ ನಾರಾಯಣಃ ವಿರಾಜತೆ ತಂ ನಾರಾಯಣಃ ಇತ್ಯಪಿ ಉಪಪಾದ್ಯ ತಸ್ಮಿನ್ ಕಮನೀಯ ವಿಗ್ರಹ ವೈಶಿಷ್ಟ್ಯ ರೂಪೇಣ ರೂಪಂ ಪ್ರತಿಪಾದಿತಂ ಉಪದಿಷ್ಟಂ. ಉಪದೇಶಃ ಇತಿ ಚೇತ್ ಅತಿ ಸನ್ನಿಹಿತೋ ಭೂತ್ವಾ ಸಮೀಪಮೇತ್ಯ ಯಥಾ ಹೃದಯಂಗಮಃ ಭವೇತ್ ಹೃದಯೇ ಗಚ್ಚೇತ್ ಹೃದಯಂ ಪ್ರವಿಶೇತ್ ತಥಾ ಉಪಪಾದನಮೇವ ಉಪದೇಶಃ. ಅತಃ ಶ್ರುತೌ ಹೃದಯಂಗಮತ್ವೇನ ರೂಪೇಣ ಪರಮಪುರುಷಸ್ಯ ಗುಣಾಃ ಉಪದಿಷ್ಟಾಃ. ಪರಮಪುರುಷಸ್ಯ ದಿವ್ಯಂ ರೂಪಂ ಅಪರಿಮಿತ ಅಸಂಖ್ಯೇಯ ಕಲ್ಯಾಣ ಗುಣ ವೈಶಿಷ್ಟ್ಯಾದಿಕಂ ಉಪಪಾದಿತಂ. ಅತಃ ಪರಮಪುರುಷಃ ಸ್ವರೂಪಃ ಸಾಕಾರಃ ಸಗುಣಃ
विग्रहसहितः कमनीयविग्रहः कमनीयत्वमपि हिरण्यश्मश्रुः हिरण्यकेशाः आप्रणखात् सर्व एव सुवर्णः इत्यनेन ज्ञायते दिव्याभरणादिभिः विशिष्टः आयुधैरुपेतः अयम् अतः परमपुरुषः सगुणः साकारः श्रुत्युक्तम् अर्थतत्त्वमेव महर्षिः व्यासः प्रतिपाद्य अस्मत्कृते उपपाद्य दर्शयति ये केचन कदाचित् परमपुरुषस्य रूपादिकं नास्तीति वदेयुः अतः अन्तस्तद्धर्मोपदेशात् इति सूत्रयाञ्चकार तदुपपादयन्ति आचार्याः योऽसौ आदित्यमण्डलवद् अन्तर्वर्ती मण्डलस्य अन्तः वर्तते सशङ्खचक्रं सकिरीटकुण्डलम् इत्याद्युक्त लक्षणः यः विराजते तप्तकार्तस्वर गिरिवरप्रभः यदा सूर्यः अस्तं गच्छति तदानीं यः प्रभाविशेषः तत्र दृश्यते तत्तादृशप्रभाविशिष्टः अरुणोदय संदर्भे अस्ताचले च परिदृश्यमान प्रभा विशेष विशिष्टः अयं परमपुरुषः अंतर्वर्ती आदित्यमण्डलान्तर्वर्ती सः सहस्रांशु शतसहस्रकिरणः मण्डले आदित्यमण्डले एव सहस्रकिरणाः वर्तन्ते तदन्तर्वर्ती परमपुरुषे आदित्य शतसहस्रकिरणादिकं वर्तते नाम मण्डलरूपेण विराजमान सूर्यस्य कृतेपि स एव प्रकाशादिकं प्रयच्छति तदाधारितप्रकाशः एव सूर्यः काशते किं केवलं सूर्यः चन्द्रः ग्रह नक्षत्र तारादिकं निखिलमपि तदायत्तप्रकाशाः एव राजन्ते सर्वेपि तदायत्तप्रकाशाः यः सूर्यमण्डल अन्तर्वर्ती शतसहस्र सूर्यकिरणः सहस्रांशु शतसहस्रकिरणः एतावत् प्रकाशवैशिष्ट्यं सूर्यापेक्षयापि शतगुणितोत्तरक्रमेण वर्तते तथापि सूर्ये विद्यमानतापः तस्मिन् नास्ति अतएव तदीय नयनं कमलायतं वर्तते तदपि इदमिदानीं जले समुत्पन्न कमल इव तदपि सुमृष्टनाल जलस्य अन्तः गभीरस्थानात् उद्धृतनालः तदानीं जलसम्बन्धः पूर्णरूपेण भवति तस्मिन् कमले अतः सर्वदा शीतलमयः भवति जलसम्बन्धेन पूर्णशीतलविशिष्टः भवति तत्तादृश अक्षिविशेषः परमपुरुषस्य नयनविशेषः अतः गंभीरांभ समुद्भूत सुमृष्टनाल नालः यदा कदाचित् अभद्रः वर्तते तदानीं जलसम्बन्धः तत्कृते न भवति अधस्तात् भूमिसम्बन्धो नास्ति कदाचित् जलमध्ये अस्ति चेदपि तत् कमलं शुष्कं भवेत्
परन्तु एवं नास्ति गम्भीराम्भसमुद्भूतसुमृष्टनालं दष्टपुष्टरूपेण नालं वर्तते। अतः तत्कृते शोषणसम्बन्धः एव नास्ति। तादृशकमलं पुण्डरीकं एते पुण्डरीकदल तदपि रविकिरणेन तद् इदानीमेव प्रातः विकासं प्राप्नोति। उषसि प्रातः रविकिरणस्पर्शेन तदानीं तदीय शीतलता मृदुता एवञ्च कोमलता यादृशी वर्तते तथादृश कोमलनयनः सः परमपुरुषः। यद्यपि सहस्रांशुः यो अस्ति तत्कृतेऽपि प्रकाशं यच्छति औष्ण्यमनुगृह्णाति तथापि तस्मिन् तन्नयने तादृश औष्ण्यं नास्ति। तद्विरुद्धरूपेण कोमलता शीतलता च राजते। तादृश पुण्डरीकनयनः शुभ्र गंभीर पुण्डरीक अमलायते क्षणः मलसम्बन्धोऽपि नास्ति। तादृशरूपेण विद्यमान अक्षिपटलम् शुभ्रो ललाटः सुष्ठु भ्रूः यस्य सः सुभ्रूः ललाट भ्रूलता सम्यक् वर्तते चेत् ललाटोऽपि सम्यक् काशते। सहस्रांशशतकिरणः तथापि भ्रूः ईषदपि शुष्कः नास्ति अस्तव्यस्तः नास्ति। ललाटोऽपि तादृशो वर्तते राजते। येषां भ्रूः सुसुन्दरा तेषां ललाटः अपि काशमानः भवति। अत एव परमपुरुषः सूर्यमण्डल अन्तर्वर्ती तथापि शुभ्रूललाटः सुसुन्दरः सुस्मित अधर विद्रुमः अधर पल्लवः सुष्ठु स्मितभावेन वर्तते। तत्र कदापि औष्ण्यकारणेन म्लानता नास्ति शुष्कता नास्ति क्लेशः नानुभूयते परमपुरुषेण। एवं रूपेण रुचिर कोमल गंडः सुंदर गंडस्थलं तदीयं तदपि कोमल रूपेण वर्तते। कंबुग्रीवः ग्रीवापि अति अन्तः यथा तत् ग्रीवा भागः कृशरूपेण भवेत् तथा वर्तते। समुन्नतांस विलंबि चारुरूप दिव्य कर्ण किसलयः अंस विलंबि अंसो नाम भुजः अंस पर्यन्तं तत् कर्णविशेषः वर्तते। तदपि चारु सुंदर रूपेण कर्णः अपि कर्णरूपेण नास्ति कमलदलरूपेण दृश्यते। इदमिदानीं समुद्भूत कमलदलः यथा भवति तथा कर्णविशेषः परिदृश्यमानः वर्तते। अतः कर्णोऽपि किसलयरूपेण अस्ति। चारु सुंदर इदमिदानीं समुत्पन्न पत्ररूपेण वर्तते। पीनायत भुजः
भुजः पीनमपि अस्ति आयतमपि अस्ति। यथा इदानीं केचन व्यायामादिकं विशेषरूपेण कृत्वा आयतं पीनं च भुजं कृत्वा राजन्ते, तद्वत् परमपुरुषः तदपेक्षया विशिष्टक्रमेण सर्वदा एव पीन आयतभुजः। चारुतर आताम्रकरतल अनुरक्तांगुलीभिः अलंकृतः। चारु नाम सुंदरम, चारुतरं नाम अतिशायित सुंदरम। अतिशायित सुंदर रूपेण अंगुल्यः वर्तन्ते। तदपि कथम्? अंगुल्यादिकमपि ताम्रेण कृतमिव भासते। आताम्रम् नाम कमलपुष्पनालसदृशं वर्तते। करतलानुरक्त अंगुलयः। ताम्रपत्रमेतत्, कमलपत्रमेतत्, तत्पत्रेण सह संस्पृष्ट अंगुलयः। अंगुलयः अपि अलंकाररूपेण वर्तन्ते। शुष्कं नास्ति, विकृतं नास्ति, कोमलदलरूपेण कमलनालरूपेण वर्तते। तैः अलंकृतः तनुमध्यः। काये मध्यभागः कृशरूपेण वर्तते। नाम पीन उदरः न कृशोदरः परमपुरुषः। उदरः कृशो भवति चेदेव हृदयभागे अंशभागे विद्यमानम् उन्नतत्वं प्रकाशते। अतः तत्र उन्नतांशः आयतविग्रहः तनुमध्यः। तनुमध्यम् इत्याकारकं कृशरूपेण वर्तते। शरीरस्य मध्यभागः नाम उदरभागः, कटिभागः अन्तर्वर्तिरूपेण भवति। नाम कृशोदरा इति स्त्रियः यदुपवर्णनं करोति तद्वत् परमपुरुषस्य उदरं पीनरूपेण न भवति। पीनता शरीरस्य सौन्दर्यं नाशयति। अतः सुन्दरविग्रहः इति चेत् सः कृश उदरः एव भवति। एवं विशालवक्षस्थलः, वक्षस्थलं पूर्णरूपेण विशालरूपेण वर्तते, विस्तृतरूपेण वर्तते। यथा श्रीमद्रामायणे उच्यते समः समविभक्ताङ्गः इति, तद्वत् अंगादिकं निखिलमपि समरूपेण वर्तते। कुत्रापि अस्तव्यस्तता नास्ति। एतस्मिन् करे यः अंगुलिविशेषः यत्प्रमाणे वर्तते तत्प्रमाणेनैव अन्यस्मिन् हस्ते अपि अंगुलिः अस्ति। करोपि एवमेव पूर्णः करः हस्तः आजानुबाहुः जानुपर्यन्तं भवति। समः समविभक्ताङ्गः आजानुबाहुः पीनवक्षः विशालाक्षः इत्यादि रूपेण यत् श्रीमद्रामायणे महर्षिणा वाल्मीकिना प्रतिपाद्यते तथा अयं परमपुरुषः
सूर्यमंडल अंतर्वर्ती रूपेण विद्यमानः समः समविभक्तांगः समविभक्त सर्वांगः अनिर्देश्य दिव्य रूप संहननः इदम् इत्थम् एवम् इति तदीयं रूपस्य दिव्यत्वं प्रतिपादयितुमेव न शक्यते। दिव्यता कीदृशी कियत् इति निर्देशः अपि कर्तुं न शक्यते। एतावत् तदीयः अंगविशेषस्य सौन्दर्यम् इति उपवर्णयितुमपि न शक्यते। अतः दिव्यरूप संहननः अनिर्देश्य दिव्यरूप संहननः वर्णः अपि गाढरूपेण भवति। स्निग्धवर्णः प्रतापवान् तदीयः वर्णः गाढरूपेण घनीभूतरूपेण भवति। कृष्णावतारे परमपुरुषस्य श्यामता अपि स्निग्धरूपेण आसीत्। रामावतारे तदीयः कोमलवर्णः अपि स्निग्धरूपेणैव आसीत्। अतः स्निग्धवर्णः एतादृशः इत्थं रूपेण विद्यमानः वर्णः सः घनीभूतरूपेण भवति। अपक्ववर्णः नास्ति, असमवर्णः नास्ति। वयं कदाचित् अस्मान् पश्यामः, मुखं पश्यामः चेत् कृष्णरूपेण, कदाचित् देहं पश्यामः चेत् किञ्चित् श्वेतरूपेण, कदाचित् अन्यत्र पश्यामः चेत् किञ्चित् रक्तरूपेण इत्यादिरूपेण अस्माकं वर्णदर्शनं रूपदर्शनम् अस्मत्कृते भवति। परन्तु परमपुरुषस्य एवं नास्ति। सम्पूर्णविग्रहः स्निग्धवर्णः। प्रबुद्धपुण्डरीकचारुचरणयुगलः चरणं पुण्डरीकचारुचरणं, पुण्डरीकस्य चारुता सौन्दर्यं यादृशं वर्तते तावत् सौन्दर्यं चरणयुगलेपि। तदपि पुण्डरीकः प्रबुद्धपुण्डरीकः, बालपुण्डरीको न। किञ्चिदिव दष्टपुष्टरूपेण विद्यमानः कमलविशेषः यो वर्तते तद्वद्विद्यमानः तदीय चरणयुगलविशेषः। स्वस्य रूपस्य अनुगुणरूपेण सः परमपुरुषः पीताम्बरस्य धारणं कृतवान्। तदीयं सौन्दर्यं तादृशम्। अतः सौन्दर्यानुगुणं तद्रूपस्य तदीयस्निग्धवर्णस्य कृते यथा रोचेत, यथा स्फुटता भवेत्, तथा तदीयवस्त्रविन्यासः अपि वर्तते। अतः तदनुगुणरूपेण पीताम्बरधरः अमलकिरीटः, दोषरहितकिरीटः। किरीटमित्याकारकमपि सः धृतवान्। तत्किरीटे कुत्रापि एकस्मिन् स्थलेपि किञ्चिदपि दोषो नास्ति। मानमपि समानम् उत्तमं वर्तते। तत्र स्वर्णादीनां विशिष्टलोहादीनां संस्पर्शः सम्बन्धोऽपि उत्तमरूपेण वर्तते। नवरत्नादीनाञ्च सर्वेषां सुसुन्दररूपेण योजना वर्तते। कुत्रापि दोषो नास्ति। परमपुरुषस्य किरीटं तादृशम् अमलकिरीटः, मलरहितकिरीटः। स्वानुरूप पीताम्बरधरः अमलकिरीट कुण्डलहार कौस्तुभ केयूर कटक नूपुरोदर बन्धनाद्यपरिमित आश्चर्य अनंत दिव्यभूषणः।
ಭೂಷಣಾದಿಕಮಪಿ ಭಿನ್ನ ಭಿನ್ನಂ ಏಕಸ್ಮಿನ್ನಪಿ ಆಭರಣೆ ಏಕೋಪಿ ದೋಷೋ ನಾಸ್ತಿ. ಅಮಲಕುಂಡಲಂ, ಅಮಲಹಾರಃ, ಅಮಲಕೌಸ್ತುಭಂ, ಅಮಲಕೇಯೂರಂ, ಉದರಬಂಧನಮಪಿ ತತ್ಕೃತೆ ಯೋಗ್ಯರೂಪೇಣ ವರ್ತತೆ, ಅನುರೂಪೇಣ ವರ್ತತೆ, ದೋಷರಹಿತರೂಪೇಣ ವರ್ತತೆ. ಏವಂ ಅನಂತಾನಾಂ ಅನೇಕಾನಾಂ ಕದಾಚಿತ್ ಇದಂ ಆಭರಣಂ ಕಿಂ ಇತಿ ಅವಗಂತುಮೇವ ನ ಶಕ್ನುಮಃ ತಾದೃಶರೂಪೇಣ ಆಶ್ಚರ್ಯಮಪಿ ಭವತಿ. ಅತ್ಯಾಶ್ಚರ್ಯ ವಿಭಿನ್ನ ಆಭೂಷಣೈಃ ಸಹ ಭೂಷಿತಃ. ಇದಾನೀಮಪಿ ಕುತ್ರಚಿತ್ ದೇವಾಲಯಂ ಪ್ರವಿಶ್ಯ ಪರಮಪುರುಷಸ್ಯ ಆಭರಣಾದಿಕಂ ಆಲೋಕಯಾಮಃ ಚೇತ್ ನಖಶಿಖಾಂತಂ ಭೂಷಣೈಃ ಅಲಂಕೃತಃ ಕಾನಿಚನ ಭೂಷಣಾನ್ಯೇವ ವಯಂ ಅವಗತ್ಯ ಇದಂ ಏತತ್ ಇತಿ ವಕ್ತುಂ ಶಕ್ನುಮಃ. ಬಹೂನಾಂ ನಾಮಾಪಿ ವಕ್ತುಂ ವಯಂ ನ ಶಕ್ನುಮಃ, ತತ್ ಕಿಮಿತ್ಯಪಿ ಅವಗಂತುಂ ನ ಶಕ್ನುಮಃ. ಏವಂ ಆಶ್ಚರ್ಯ ಆಭೂಷಣಾದಿಕಂ ಪರಮಪುರುಷಸ್ಯ ದಿವ್ಯಂ ಆಭೂಷಣಂ, ಅಪರಿಮಿತಂ ಆಭೂಷಣಂ, ಅಮಲಂ ಆಭೂಷಣಂ. ಏಕಸ್ಮಿನ್ನಪಿ ಆಭೂಷಣೆ ದೋಷಸಂಬಂಧಃ ನಾಸ್ತಿ. ಸಾಮಾನ್ಯ ಲೋಹಾದಿನಾ ವಾ ಸಾಮಾನ್ಯ ರತ್ನಾದಿನಾ ವಾ ಯೋಜಿತಂ ನ ಭವತಿ ಪರಮಪುರುಷಸ್ಯ ಆಭೂಷಣಾದಿಕಂ. ಡೂಪ್ಲಿಕೇಟ್ ನಾಸ್ತಿ, ಸರ್ವಂ ಒರಿಜಿನಲ್, ಯಥಾಯಥಂ ತದ್ವದೇವ. ವಜ್ರಮಿತಿ ಚೇತ್ ವಜ್ರಮೇವ, ನವರತ್ನಮಿತಿ ಚೇತ್ ನವರತ್ನಮೇವ. ಏವಂ ರೂಪೇಣ ವಿಭಿನ್ನೈಃ ದೋಷರಹಿತೈಃ ರತ್ನಾದಿಭಿಃ ವಿಶಿಷ್ಟ ಅನೇಕ ಅಪರಿಮಿತ ಸ್ವಾನುರೂಪ ಆಭೂಷಣೈಃ ಅಯಂ ಪರಮಪುರುಷಃ ಭೂಷಿತಃ. ಏವಂ ತತ್ರ ದೃಶ್ಯಮಾನಃ ಶಂಖಚಕ್ರ ಗದಾಸಿ ಶಾರ್ಂಗಾದಿ ಅಪರಿಮಿತ ಆಭೂಷಣೈಃ ಅಪರಿಮಿತ ಆಯುಧೈಃ ಅಪಿ ಭೂಷಿತಃ. ಅಸಿ ಶಾರ್ಂಗ ಶ್ರೀವತ್ಸ ವನಮಾಲಾ ಅಲಂಕೃತಃ. ಆಭೂಷಣಾದಿಕಮಪಿ ಸರ್ವಂ ಯಥಾ ತತ್ಕೃತೆ ಅಲಂಕಾರಃ ತಥಾ ಆಯುಧಾದಿಕಮಪಿ ತತ್ಕೃತೆ ಅಲಂಕಾರರೂಪೇಣ ವರ್ತತೆ. ತಸ್ಯ ರಕ್ಷಣಾರ್ಥಂ ಅಲಂಕಾರ ಆಭೂಷಣ ಆಯುಧಾದಿಕಂ ನ, ತಸ್ಯ ಅಲಂಕರಣಾರ್ಥಂ ಆಯುಧಾದಿಕ. ತಸ್ಯ ಅಲಂಕಾರಃ ಅಸ್ಮಾಕಂ ದರ್ಶಕಾನಾಂ ಭಕ್ತಾನಾಂ ಕೃತೆ ರಕ್ಷಕಃ. ತದರ್ಥಮೇವ ಧ್ರಿಯಮಾಣಃ ಅಯಂ ಆಯುಧವಿಶೇಷಃ. तेपि आयुधाः अपरिमिताः अनेकाः परमपुरुषस्य कृते अनुरूपाः. किरीट केयूर तदस्ति. अलङ्कृतः अनवधिकातिशय सौन्दर्याहृत अशेष मनः. एतावद अत्याश्चर्य आभूषणादिकम् आयुधादिकं च धृतवान्. अतः सर्वेषां दृष्टिं सः परमपुरुषः आकर्षति. तदीय सौन्दर्यम् अस्मान् सर्वान्नपि आकृष्य स्थापयति. तोळ कंडाल तोळे कंडार इत्याद्युक्तरीत्या परमपुरुषस्य एकैकम् अवयवम् एकैकम् अङ्गम् एकैकम् आयुधम् एकैकम् आभूषणमपि पश्यन्तः तत्रैव आकृष्टाः ततोऽप्यग्रे गन्तुमेव शक्ताः न भवन्ति, तथा आकृष्टाः भवन्ति.
अतः स्पष्टयन्ति। अतिशय सौन्दर्याहृत अशेष मनोदृष्टि, केवलं दृष्टेरेव आकर्षणं न करोति, मनसा सहित मनसा सह दृष्टेः आकर्षणं करोति। सन्मनाः आकृष्टाः भवन्ति, मनसा दृष्ट्या च आकृष्टाः, अतः तस्मात् अन्यत्र गन्तुं न प्रभवन्ति। अतः मंदिरादिषु दिव्यमंगलविग्रह विशिष्टस्य परमपुरुषस्य आकर्षणे एव रताः सन्तः तमेव पश्यन्तः योगिनः अपि ध्यानावस्थायामपि तमेव पश्यन्तो भवन्ति। तदाकृष्टमनोनयनाः तस्मात् बहिरेव न गच्छन्ति, तथा सततं तस्मिन् भवन्ति। सततं वयं तस्मिन् मनसा दृष्ट्याश्च पूर्णरूपेण यथा भवितुं शक्ताः भवेम, तथा परमपुरुषः आयुध आभूषणादिभिः अलङ्कृतः दिव्यरूपविशिष्टः। तद्दिव्यता एव अस्मान् आकर्षति खलु। मनः दृष्टिः, दृष्टिरपि तत्रैव तिष्ठति, मनः अपि तत्रैव तिष्ठति। तदीय एकैकस्य अंगस्य, एकैकस्य आयुधस्य, एकैकस्य आभूषणस्य यत् लावण्यम्, अंगसौन्दर्यं, तदपि येनमाकर्षति। लावण्यामृतपूरित अशेष चराचर भूतजातः अत्यद्भुत अचिन्त्य नित्य यौवनः। एकैकम् अंगम्, एकैकम् आयुधम्, एकैकं लोकमपि निखिलं तस्य कृते अंगरूपेण भवति। अतएव अयं विश्वरूपः। निखिलमपि तस्य कृते भूषणरूपेण भवति। भूतजातः अपि तदीयः एव। अशेष चराचर भूतजातः अयं परमपुरुषः। अतः परमपुरुषे एव सर्वं दृश्यते। सर्वं परमपुरुषे यदा दर्शनं भवति तदानीमेव परमपुरुषस्य विश्वरूपदर्शनं भवति। प्रपंच शरीररूपेण परमपुरुषस्य दर्शनम्। अत्यद्भुत अचिन्त्य नित्य यौवनः। नित्यं षोडशवर्षीयः इत्युच्यते खलु, तद्वत् नित्य यौवनः। मंदिरादिषु परमपुरुषस्य दर्शनं वयं कुर्मः दिव्यमङ्गलविग्रहविशिष्टवेषेण। नित्यमपि तत्स्वरूपेणैव दर्शनं कुर्मः। कदापि परमपुरुषस्य दर्शने अस्मत्कृते क्षीणभावः एव नायाति। यथा अस्माकं देहादिकं शीर्यते, शरीरतां प्राप्नोति, परमपुरुषस्य विग्रहः एव नास्ति। एवं नित्ययौवनः सः परमपुरुषः। पुष्पहास सुकुमारः। पुष्पं पुष्पविशेष एव हासरूपेण भवति, विस्तृतो भवति। तदुपरि वयं चलामः चेत् यावत् सुकुमारता अनुभूयते तावत् सुकुमारता परमपुरुषस्य शरीरे दिव्यमङ्गलविग्रहे। अतः अयं परमपुरुषः पुष्पहास सुकुमारः। यथा लघुशिशुः पुष्पहास सुकुमारो भवति, तथा परमपुरुषः पुष्पहास सुकुमारः। नित्ययौवनः।
ಪುಣ್ಯಗಂಧವಾಸಿತ ಅನಂತ ದಿಗಂತರಾಲಃ ಸ್ವಕೀಯೇನ ಪುಣ್ಯಗಂಧೇನೈವ ಸರ್ವತ್ರಾಪಿ ಪರಮಪುರುಷಃ ವ್ಯಾಪ್ಯ ವಿರಾಜತೆ ಅನಂತ ದಿಗಂತರಾಲಃ ಏಕಾಪಿ ದಿಕ್ ನಾಸ್ತಿ ಯತ್ರ ಪರಮಪುರುಷಃ ಅಂತಃ ನ ನಿಲೀನಃ ಸರ್ವತ್ರಾಪಿ ವ್ಯಾಪ್ಯ ವರ್ತತೆ ಯಥಾ ಗಂಧಃ ಸಮೀಪಸ್ಥ ಆಕಾಶೆ ಸರ್ವತ್ರಾಪಿ ವ್ಯಾಪ್ಯ ವಿತಿಷ್ಠತೆ ತಥಾ ಪರಮಪುರುಷಃ ಸ್ವಕೀಯ ಗಂಧೇನೈವ ಸರ್ವತ್ರಾಪಿ ವ್ಯಾಪ್ಯ ವರ್ತತೆ ಸ್ವಕೀಯ ರೂಪೇಣೈವ ವಿಭುಸ್ವರೂಪೇಣೈವ ವ್ಯಾಪ್ಯ ಭವತಿ ಅನಂತ ದಿಗಂತರಾಲಃ ಸ್ವವಾಸನಾವಾಸಿತ ದಿಗಂತರಾಲಃ ಪರಮಪುರುಷಸ್ಯ ವಾಸನಯಾ ಏವ ಸರ್ವಂ ವಾಸಿತಂ ವಸಿತಂ ವ್ಯಾಪ್ತಂ ಸರ್ವಾಸ್ವಪಿ ದಿಕ್ಷು ಉಪರಿಷ್ಟಾತ್ ಅಧಸ್ತಾತ್ ಪೂರ್ವತಃ ಪಶ್ಚಿಮತಃ ಅವಾಂತರ ದಿಕ್ಷು ಸರ್ವತ್ರಾಪಿ ವ್ಯಾಪ್ಯ ವರ್ತತೆ ತ್ರೈಲೋಕ್ಯಾಕ್ರಮಣ ಪ್ರವೃತ್ತ ಗಂಭೀರ ಭಾವಃ ಲೋಕತ್ರಯಮಪಿ ಆಕ್ರಮ್ಯ ವ್ಯಾಪ್ಯ ವರ್ತತೆ ಲೋಕತ್ರಯಂ ಲೋಕಸಪ್ತಕಂ ಚತುರ್ದಶ ಲೋಕಾದಿಕಂ ನಿಖಿಲಮಪಿ ವ್ಯಾಪ್ಯ ವರ್ತತೆ ಆಕ್ರಮ್ಯ ಭವತಿ ಅತಯೇವ ತ್ರಿವಿಕ್ರಮರೂಪೇಣಾಪಿ ಅವತಾರಂ ಕೃತ್ವಾ ತದೀಯ ಆಕ್ರಮಣ ವ್ಯಾಪ್ತಿಂ ಪ್ರದರ್ಶಯಾಮಾಸ ಪರಮಪುರುಷಃ ವಾಮನರೂಪೇಣ ಸಮಾಗತ್ಯ ಸ್ವಕೀಯ ಆಕ್ರಮಣ ವ್ಯಾಪ್ತಿಂ ಪ್ರದರ್ಶಯತಿ ಖಲು ಸರ್ವಥಾ ಸಹ ಪರಮಪುರುಷಃ ನಿಖಿಲಮಪಿ ಲೋಕಂ ಆಕ್ರಮ್ಯ ವರ್ತತೆ ವ್ಯಾಪ್ಯ ವರ್ತತೆ ಆಕ್ರಮ್ಯ ವರ್ತತೆ ವಿದ್ಯಮಾನಸ್ಸನ್ನಪಿ ತದ್ ಗಂಭೀರಭಾವೇನ ಮಂದಿರಾದಿಷು ತ್ರಿವಿಕ್ರಮರೂಪೇಣ ವಿದ್ಯಮಾನ ಪರಮಪುರುಷಸ್ಯ ದರ್ಶನಮಪಿ ಪಶ್ಯಾಮಃ ಚೇತ್ ಆಕ್ರಮ್ಯ ವ್ಯಾಪ್ಯ ವಿದ್ಯಮಾನೋಪಿ ಸಹ ಪರಮಪುರುಷಃ ಗಂಭೀರರೂಪೇಣ ವಿತಿಷ್ಠತೆ ತಾದೃಶಗಂಭೀರಭಾವಃ ಪರಮಪುರುಷಸ್ಯ ಕರುಣಾನುರಾಗ ಮಧುರಲೋಚನಾವಲೋಕಿತಾಶ್ರಿತವರ್ಗಃ ಗಂಭೀರಭಾವೇನಾಪಿ ವರ್ತತೆ ತಥಾಪಿ ಕರುಣಾಪೂರಿತ ಕಮಲ ನಯನೇನ ಅಸ್ಮಾನ್ ಸರ್ವಾನ್ನಪಿ ಪಶ್ಯತಿ ಯೇ ಪರಂ ಪರಮಪುರುಷಸ್ಯ ಆಶ್ರಿತಾಃ ವರ್ತಂತೆ ತೇಷಾಂ ಸರ್ವೇಷಾಮಪಿ ಕರುಣಾಪೂರಿತ ದರ್ಶನೇನ ಅವಲೋಕಯತಿ ಯೋಯಂ ಆಶ್ರಿತವರ್ಗಃ ವರ್ತತೆ ತಂ ವರ್ಗಂ ಸಂಪೂರ್ಣಮಪಿ ಕರುಣಾಪೂರಿತ ಆಲೋಕನೇನ ಆಲೋಕಯತಿ ಆಲೋಕನಶೀಲಃ ಸಹ ಪುರುಷ ವರಃ ಶ್ರೇಷ್ಠಪುರುಷಃ ಅತಃ ಪುರುಷೋತ್ತಮಃ ಪೂರ್ಣರೂಪೇಣ ಅಯಂ ಪುರುಷಃ ವಿತಿಷ್ಠತೆ ಅತಃ ಸ ಏವ ಪೂರ್ಣಪುರುಷಃ ಪೂರ್ಣಪುರುಷೋತ್ತಮಃ ಅಪಿ ಸಹ ತತ್ರ ದರೀದೃಶ್ಯತೆ ಕುತ್ರ ಮಂಡಲ ಅಂತರ್ವರ್ತಿತ್ವೇನ ರೂಪೇಣ ದೃಶ್ಯತೆ ದರೀದೃಶ್ಯತೆ ಅಸೌ ಆದಿತ್ಯ ಮಂಡಲಾಂತರ್ವರ್ತಿತ್ವೇನ ರೂಪೇಣ ಕಮನೀಯ ವಿಗ್ರಹ ಏತಾದೃಶಃ ದರೀದೃಶ್ಯತೆ ತದೇವ ತತ್ರ ಉಪಪಾದಿತಂ ಹಿರಣ್ಯಶ್ಯೇಷೋಂತರಾದಿತ್ಯೇ ಹಿರಣ್ಯಶ್ಮಶ್ರುಃ ಹಿರಣ್ಯಕೇಶಃ ಪ್ರಣಖಾತ್ ಸರ್ವ ಏವ ಸುವರ್ಣಃ ಇತಿ ಅತಯೇವ ಅಂತಸ್ತದ್ಧರ್ಮೋಪದೇಶಾದಿತ್ಯಾಕಾರಕ ಸೂತ್ರಸ್ಯ ಕೃತೆ ವಿಷಯವಾಕ್ಯರೂಪೇಣ ತದೇವ ಭವತಿ
य एषोऽन्तरादित्ये हिरण्यश्मश्रुः हिरण्यकेशः इत्यादि वाक्यमेव। धर्मोपदेशात् सः धर्मः तस्मिन् अस्ति। सः परमपुरुषः निखिलजगदुदयविभवलयलीलः आदित्यान्तर्वर्ति कमनीयविग्रहः सः परमपुरुषः सम्पूर्णजगत्सृष्टिस्थितिलयहेतुः। सृष्टिस्थितिलयादिकं तत्कृते लीला क्रीडा। क्रीडा इत्युक्त्या अनायासः दृश्यते। क्रीडायाम् आयासः न भवेत्। आयासो भवति चेत् सा क्रीडा एव न। यदा धनकनकादिकं संस्थाप्य क्रीडा क्रियते तदानीम् आयासो भवति, टेन्शन् भवति। मया कथमपि विजयः प्राप्तव्यः एव इत्येवं रूपेण भवति। तन्न भवेत्। तदानीमेव न भवति यदा तत्र मध्ये किमपि उपायनादिकं न भवति। अतः जयकारणरूपेण किमपि न भवेन्मध्ये, तदानीं लीलारूपेण क्रीडा भवति, आनन्देन भवति। अतः क्रीडा कदापि द्यूतरूपा न भवेत्। सद्यः सर्वत्रापि क्रीडा द्यूतरूपेणैव भवति। अतः सर्वेषां कृते क्रीडायामपि टेन्शन्। क्रीडां ये पश्यन्ति तेषां कृतेपि टेन्शन्। पश्यन्तः एव अस्माकं राष्ट्रम्, अस्माकं स्थानम्, अस्माकं जनः विजयं प्राप्नुयात्, अन्यथा अस्मत्कृते अपमानम् इत्येवं रूपेण तन्मनसि संस्थाप्य आलोकयन्ति। अतः तेषां कृतेपि टेन्शन्। क्रीडां ये कुर्वन्ति तेपि एवमेव भवन्ति। तत्र लीला न दृश्यते। यत्र मध्ये किमपि न भवति, प्रायः बालाः क्रीडन्ति पश्यन्तु, तत्र मध्ये किमपि न भवति। बालः यदा किञ्चिदिव वयः अधिको भवति तदानीं मया जेतव्यम् इत्यादि भावादिकं मन्दम् आयाति। तदानीमेव क्रीडायां क्रीडात्वम् अनायासत्वम् अपगच्छति, आयासः आयाति। परमपुरुषः निखिलं जगत् सृजति, रक्षति, विनाशयति अपि, सर्वं लीलया करोति। अतः क्रीडारूपेण भवति तत्कृते। अतः विभवलयलीलः सर्वत्रापि कल्याणसम्बन्धः एव, शुभसम्बन्धः एव। अतः हेयसम्बन्धो नास्ति। निरस्तसमस्तहेयः समस्तकल्याणगुणनिधिः। कल्याणगुणनिधिः हेयप्रतिभटः, अत एव सर्वविलक्षणः। अस्मासु सर्वत्रापि हेयसम्बन्धोऽस्ति। केचन एव कल्याणगुणाः कदाचित् भवन्ति। अतः अस्मभ्यः सः परमपुरुषः विलक्षणः, अस्मत्सदृशः नास्ति। स्व इतर समस्तवस्तु विलक्षणः, चेतनाचेतन समस्त प्रपंच विलक्षणः अयं परमपुरुषः, परब्रह्म। अतएव परमपुरुषः, परं ब्रह्म, परमात्मा इत्यादि शब्दैः वाच्यः समस्त प्रपंचस्य कारणरूपेण विद्यमानः अयं नारायणशब्दवाच्यः स एव इति अवगम्यते। स एव नारायणः इत्यवगम्यते।
आदित्यमण्डलान्तर्वर्ति परमपुरुषः एव नारायणः। अतः उक्तं ध्येयः सदा सवितृमण्डलमध्यवर्ति नारायणः इत्यादिना। तस्यैव धर्मः एवं रूपेण उपपादितः श्रुतिषु। उपपादनादेव हेतोः येभिः सर्वैः अपि वाक्यैः स एव प्रतिपादितः। स कुत्र वाक्यैः उपदेशः कृतः? स एष सर्वेषां लोकानामीष्टे। लोकानाम् ईष्टे ईशितृत्वं कामानां सर्वेषां कामानामीष्टे। अस्माकं कामानामपि ईशितृत्वं नियमनं स एव करोति। एष सर्वभ्यः पाप्मभ्यः उदितः। पाप्मभ्यः उदितः, पाप्मभ्यः बहिर्वर्तते। वयं सर्वेपि पाप अंतर्वर्तिनः। सः पाप्मभ्यः उदितः, बहिरागतः। तस्यैते गुणाः, पाप्मभ्यः उदितः, अतः हेयगुणरहितः। तस्यैते गुणाः सर्वस्य वशी सर्वस्य ईशानः। सर्वस्य समस्तस्य प्रपञ्चस्य स्वेतर समस्त प्रपञ्चस्य अयं परमपुरुषः ईशः। अतः तस्मिन् ईश्वरत्वमस्ति, अयनत्वम् अस्ति। नराणाञ्च सर्वेषाम् अयम् अयनम्, अतः नारायणः। सर्वेभ्यः अपेक्षया अयं परमपुरुषः महान् बृहत्, अतः परं ब्रह्म। श्रुतौ अपहत पाप्मा विजरो विमृत्युर्विशोकः विजिघत्सः अपिपासः। अस्मासु विद्यमान पिपासादिकं जरा इत्यादिकं किमपि तस्मिन् नास्ति। पाप्म नास्ति। अपहतं पाप्म यस्मात् सः अपहत पाप्मा। पूर्णरूपेण दूरं गतं नास्त्येव। जरा नास्ति, मृत्युर्नास्ति। सर्वदा सत्यसङ्कल्पः सत्यो भवति तस्य। तस्मिन् विद्यमानाः कामाः गुणाः सत्याः, अविद्यमानाः न। सत्यकामः अयं परमपुरुषः। सत्यः कामः गुणः यस्य सः सत्यकामः। कामः असत्यो नास्ति, गुणः असत्यो नास्ति। एवं रूपेण विद्यमानः इति स्वयं स्वतः श्रुतिः वक्ति। विश्वतः परमं नित्यं विश्वन्नारायणं हरिं। पतिं विश्वस्य आत्मेश्वरम्। आत्मनाञ्च एतेषां सर्वेषां जीवानाम् ईश्वरः अयं। पतिः अयं नारायणशब्दवाच्यः हरिशब्दवाच्यः। विश्वस्य अयम् ईश्वरः, विश्वमेव तस्य रूपम्, अतः इदं परं ब्रह्मैव विश्वम्। इदं विश्वमपि नित्यम्, अनित्यं नास्ति। परमं नित्यं, विश्वतः परमं नित्यं विश्वं नारायणं हरिं। यद्विश्वं वयं पश्यामः तदपेक्षयापि परमविश्वरूपेण विद्यमानः सः परमपुरुषः परं ब्रह्म नित्यरूपेण विद्यमानः नारायणशब्दवाच्यः हरिशब्दवाच्यः पतिशब्दवाच्यः आत्मेश्वरशब्दवाच्यः अयम्। अतः विभिन्नैः वाक्यैः
ಪ್ರತಿಪಾದಿತಾಃ ತದರ್ಥತತ್ವಮೇವ ಅಂತಸ್ತರ್ಧರ್ಮೋಪದೇಶಾತ್ ಇತಿ ಸೂಕ್ಷ್ಮರೂಪೇಣ ಸೂತ್ರರೂಪೇಣ ಮಹರ್ಷಿಃ ವ್ಯಾಸಃ ಉಪಪಾದನಮಕರೋತ್. ಅತಃ ಬ್ರಹ್ಮಸೂತ್ರಾದ್ಯಾಲೋಕನೇನಾಪಿ ಪರಮಪುರುಷಸ್ಯ ದಿವ್ಯರೂಪಸಿದ್ಧಿಃ ಭವತಿ. ದಿವ್ಯರೂಪಂ ವರ್ತತೆ ಇತಿ ಸ್ಪಷ್ಟರೂಪೇಣ ಅವಗತಂ ಭವತಿ. ಶ್ರುತೌ ಪ್ರೋಕ್ತಂ ಸ್ಫುಟಂ ಭವತಿ ಇತ್ಯರ್ಥಃ. ಅತಃ ಪರಮಪುರುಷಸ್ಯ ದಿವ್ಯರೂಪನಿಷೇಧಃ येन केनापि कारणेन कैश्चिद्भिरपि कर्तुं न शक्यत एव इत्यभिप्रायः. व्यासः अकथयत् अन्येपि पूर्वाचार्याः एतस्मिन् विषये पूर्वोक्तम् अर्थतत्त्वं कथं स्पष्टयन्ति तद्विषये वाक्यकारः यः बोधायनः द्रविडभाष्यकारः एतेषां सर्वेषां च वचांसि उपादाय पुनरपि सप्रमाणं दिव्यरूपस्वरूपत्वं परमपुरुषस्य दृढं प्रतिपादयिष्यति. तत् कथमिति अग्रिमे वर्गे आलोकयामः. वाक्यकारश्च एतत् सर्वमाह. श्रीमते रामानुजाय नमः.